श्रीमद्रामायणे वाल्मीकीये आदिकाव्ये अरण्यकाण्डे 1सप्ततितमः सर्गः। पुरा राममहाबाहो महाबलपराक्रमा रूपमासीन्ममाचिन्त्यम् त्रिषु लोकेषु विश्रुतम्। यथा सोमस्य शक्रस्य सूर्यस्य च यथा वपुः सोऽहं रूपमिदं कृत्वा लोकवित्रासनं महत् ऋषीन् वनगतान् राम त्रासयामि ततस्ततः। ततस्थूलशिरा नाम महर्षिः कोपितो मया सञ्चिन्वन् विविधं वन्यं रूपेणानेन धर्षितः। तेनाहमुक्तः प्रेक्ष्यैवम् घोरशापाभिधायिना एतदेव नुशंसं ते रूपमस्तु विगर्हितम्। स मया याचितः क्रुद्धः शापस्यान्तो भवेदिति अभिशापकृतस्येति तेनेदं भाषितं वचः। यदा छित्त्वा भुजौ रामः त्वां दहेद्विजने वने तदा त्वं प्राप्स्यसे रूपं स्वमेव विपुलं शुभम्। श्रिया विराजितं पुत्रं दनोस्त्वं विद्धि लक्ष्मण इन्द्रकोपादिदं रूपं प्राप्तमेवं रणाजिरे। अहं हि तपसोऽग्रेण पितामहमतोषयम् दीर्घमायुः समे प्रादात् ततो मां विभ्रमो स्पृशत्। दीर्घमायुर्मया प्राप्तं किं मे शक्रः करिष्यति इत्येवं बुद्धिमास्थाय रणे शक्रमधर्षयम्। तस्य बाहुप्रयुक्तेन वज्रेण शतपर्वणा सक्थिनी चैव मूर्धा च शरीरे सम्प्रवेशितम्। स मया याच्यमानः सन् नानयद्यमसादनम् पितामहवचः सत्यम् तदस्त्विति ममाब्रवीत्। अनाहारः कथं शक्तः भग्नसक्थिशिरोमुखः वज्रेणाभिहतः कालं सुदीर्घमपि जीवितुम्। एवमुक्तस्तु मे शक्रः बाहूयोजनमायतौ प्रादादास्यञ्च मे कुक्षौ तीक्ष्णदंष्ट्रमकल्पयत्। सोऽहं भुजाभ्यां दीर्घाभ्यां सङ्कृष्यास्मिन् वनेचरान् सिंहद्विपमृगव्याघ्रान् भक्षयामि समन्ततः। स तु मामब्रवीदिन्द्रः यदा रामः स लक्ष्मणः
छेत्स्यते समरे बाहू तदा स्वर्गं गमिष्यसि। अनेन वपुषा राम वनेऽस्मिन् राजसत्तमा यद्यत्पश्यामि सर्वस्य ग्रहणं साधु रोचये। अवश्यं ग्रहणं रामः मन्येऽहं समुपैष्यति इमां बुद्धिं पुरस्कृत्य देहन्यासकृतश्रमः। स त्वं रामोऽसि भद्रं ते नाहमन्येन राघव शक्यो हन्तुं यथा तत्त्वं एवमुक्तं महर्षिणा। अहं हि मतिसाचिव्यं करिष्यामि नरर्षभा मित्रं चैवोपदेक्ष्यामि युवाभ्यां संस्कृतोऽग्निना। एवमुक्तस्तु धर्मात्मा दनुना तेन राघवः इदं जगादवचनं लक्ष्मणस्योपसृण्वतः। रावणेन हृता भार्या मम सीता यशस्विनी निष्क्रान्तस्य जनस्थानात् सह भ्रात्रा यथा सुखम्। नाममात्रं तु जानामि न रूपं तस्य रक्षसः निवासं वा प्रभावं वा वयं तस्य न विद्महे। शोकार्तानामनाथानां एवं विपरिधावतां कारुण्यं सदृशं कर्तुम् उपकारे च वर्तताम्। काष्ठान्यादाय शुष्काणि काले भग्नानि कुञ्जरैः धक्ष्यामस्त्वां वयं वीरा श्वभ्रे महति कल्पिते। स त्वं सीतां समाचक्ष्व येन वा यत्र वा हृता कुरु कल्याणमत्यर्थं यदि जानासि तत्त्वतः। एवमुक्तस्तु रामेण वाक्यं धनुरनुत्तमम् प्रोवाच कुशलो वक्तुं वक्तारमपि राघवम्। दिव्यमस्ति न मे ज्ञानं नाभिजानामि मैथिलीं यस्तां ज्ञास्यति तं वक्ष्ये दग्धः स्वं रूपमास्थितः। अदग्धस्य तु विज्ञातुं शक्तिरस्ति न मे प्रभो राक्षसं तं महावीर्यं सीता येन हृता तव। विज्ञानं हि मम भ्रष्टं शापदोषेण राघव स्वकृतेन मया प्राप्तं रूपं लोकविगर्हितम्। किन्तु यावन्नयात्यस्तं सविता श्रान्तवाहनः तावन्मामवटे क्षिप्त्वा दह राम यथाविधि। दग्धस्त्वयाहमवटे न्यायेन रघुनन्दन वक्ष्यामि तमहं वीरा
यस्त्वं ज्ञास्यति राक्षसम् तेन सख्यं च कर्तव्यं न्याय्यवृत्तेन राघव कल्पयिष्यति ते प्रीतः साहाय्यं लघुविक्रमः न हि तस्यास्त्यविज्ञातं त्रिषु लोकेषु राघव सर्वान् परिश्रुतो लोकान् पुरासौ कारणान्तरे इति आर्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये अरण्यकाण्डे 170तमः सर्गः।